તરનો શોક બનીને પાને તરનો શોક માયરા માયાઓ લપતા ઓડી નવો રંગ ચુંદડી પાય ઝાંઝર નો જણકાર પાય ઝાંઝર નો જણકાર માયરા માયાઓ हरि ओम महा बोलिए द्वारकाधीश भगवान की जय। दादा तमे जाओ मदद माथी। रुक्ष्मणी मैया की जय। ओम स्वस्ति निधिजमान भाले तिलकम कुर्यात। ओम स्वस्ति न इंद्रो वृद्धस्रवा स्वस्ति न पूषा विश्ववेदा स्वस्ति नस्तारक्षो अरिष्टनेमे स्वस्ति नो बृहद्बर्दधातु भद्रं कर्णेभिः देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गे स्तुष्टुवागुंसस्तनो बिर्व्यसेमहि देवहितञ्जदायो द्योः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोकदया शान्तिः वनर्वदया शान्तर्वै देवा शान्ति ब्रह्म शान्तिः सर्वगो शान्तिः शान्तिरेव शान्तिः सुशान्तिर्भवतु सर्वारिष्ट शान्तिर्भवतु। ब्याज जोड़े देवताओं नमस्कार करिए। श्रीमन महागणाधिपतये नमः। इष्ट देवताभ्यो नमः। लक्ष्मी नारायणाभ्यां नमः। उमा महेश्वराभ्यां नमः। मातृ पितृक्रमलेभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। एतत्क्रम दान देवताभ्यो नमः। विनायकं गुरुं भानु ब्रह्मा विष्णु महेश्वरान् सरस्वती प्रणम्यादो सर्वकार्यार्थ सिद्धयेत। बधाय हाथ में पानी राखजो। बधाय लई लो हाथ में पानी। આપણે કન્યાદાનનો સંકલ્પ કરીએ। 3 વાર વિષ્ણુ ભગવાનનું નામ લઈ લેજો। ઓમ મહા લઈ લ્યો બધાય થોડું થોડું પાણી। 3 વાર વિષ્ણુ ભગવાનનું નામ લઈ લેજો। વિષ્ણવે નમઃ વિષ્ણવે નમઃ વિષ્ણવે નમઃ। વિષ્ણોર્વિષ્ણુર્વિષ્ણુ શ્રીમદ્ભગવતો महापुरुषस्य विष्णुराज्ञा वर्तमानस्य अद्य ब्रह्मणो द्वितीयपरार्धे श्री श्वेतवारा कल्पे सप्तमिन्द्रे अष्टाविंशतितमे कलियुगे कलिप्रथम चरणे भूलोके भारतवर्षे भरतखण्डे जम्बूद्वीपे आर्यावर्तान्तर्गतः उत्तराञ्चलप्रदेशान्तर्गतः हरिद्वारक्षेत्रान्तर्गतः ओम गंगा मैया सन्निधौ अत्राद्यमासोत्तमे मासे उत्तमे मासे ओम पुरुषोत्तम मासे शुक्लपक्षे दशम्यां तिथौ भृगुवासरान्वितायां मह काश्यप गोत्रोत्पन्नः। बधाय पोतपोतानुं नाम लई लेजो। ममे उच्चार करी जाजो। मम आत्मना श्रुते स्मृते पुराणोक्त वेदोक्त शास्त्रोक्त निगमोक्त पुण्य फल प्राप्त्यर्थम महाप्राप्त लक्ष्म्याः प्राप्त्यर्थम प्राप्त लक्ष्म्याः चिरकालं संरक्षणार्थम सकल मन इच्छित कामना
संसिद्ध्यर्थं लोके सभायां राजद्वारे व्यापारे सर्वत्र यश विजय कीर्तिलाभादि प्राप्त्यर्थं वा अखिल कुटुंब सहितस्य सप्सो समस्त भय व्याधि जरा पीडा मृत्यु परिहार द्वारा आयु आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं महा धर्म अर्थ काम मोक्ष चतुर्विध पुरुषार्थ सिद्ध्यर्थं महा आधिदैविक आधिभौतिक आध्यात्मिक त्रिविध ताप उपशमनार्थं महा इंद्रादि 10 दिक्पाल देवतानां कृपा प्रसन्नता सिद्ध्यर्थं महा बधाय पितृओने याद करी जाजो। समस्त पितृजनानां उद्धारणार्थे गोलोक रुद्रलोक अहोम वैकुंठलोक शिवलोक प्राप्त्यर्थं असद्गति विनाशार्थं सद्गति प्राप्त्यर्थं આજે ભગવાનના લગ્ન નિમિત્તે આપણે મોટામાં મોટું દાન કરીએ છીએ કન્યાદાન। આ શાસ્ત્રમાં ઉત્તમ દાન કીધું છે। આ દાન કરવાથી આપણા સમસ્ત પિતૃનો ઉદ્ધાર થાય। ગંગાના કિનારે અને ભાગવતના સાનિધ્યમાં આપણે ભગવાનના લગ્ન કરીએ તો જેટલું બને એટલું આપણે દાન કરીએ। સોનાનું દાન, ચાંદીનું દાન, એ ન બને તો વસ્ત્રનું દાન, અને એ ન બને તો આપણે દક્ષિણા દાન। મનમાં સંકલ્પ કરવાનો અમે આજે એટલે દક્ષિણા આપશું। એ દક્ષિણા દ્વારા આપણા સમસ્ત પિતૃઓને ઉત્તમ ગતિની પ્રાપ્તિ થાય એ ભગવાનને પ્રાર્થના કરીએ। ઓમ ભૂર્ભુવઃ સ્વઃ અદ્ય દિને ભગવન દ્વારકાધીશ રૂક્ષ્મણી દેવીનામ વિવાહ સંસ્કાર નિમિત્તાંગીભૂતંચ કન્યાદાન નિમિત્તે સુવર્ણદાન વસ્ત્રદાન રજતદાન गोदान सर्वदान निमित्ते दक्षिणां दास्येत् तेन पुण्येन भगवान द्वारकाधीश पितृनाण देवता प्रियदान नमः। भगवानना चरणों बद्र देजो। श्री कृष्णार्पणमस्तु। भगवान ने चांदलो चोखा करी वरमाळा पेरावी देजो। ओम विनायकं गुरुं भानो ब्रह्मा विष्णु महेश्वरान् सरस्वतीं प्रणम्यादो सर्वकार्यार्थ सिद्धये सर्वकार्यार्थ सिद्धयेत तदेव लग्नं सुदिनं तदेव ताराबलं च द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपते ते द्रियुगं स्मरामि स्वस्तुतया विना साक्षात् धर्म कल्याण वृद्धिदा विनायक प्रिया नित्य तां च स्वस्तिं ब्रुवन्तु नः। ओम सुमृतं शुभलग्नं क्षेमं कल्याणम् आरोग्यं निर्विघ्नेन शुभं भवतु मनोकामना सिद्धिरस्तु। ब्याज जोड़ी प्रार्थना करिए। श्री कृष्ण गोविंद हरे मुरारी हे नाथ नारायण वासुदेवा जिह्वे पिबस्वा मृत में तदेव गोविंद दामो धर्माधवेते या देवी सर्वभूतेषु लक्ष्मी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। नमस्कारान् नमस्करोमि। जे दान दक्षिणा अर्पण करवाना होय भगवान ने अडाड़ी पछी दान दक्षिणा अर्पण करी देजो। श्री कृष्णार्पणमस्तु। आपे सोना दान कोई आपे रूपा दान कोई आपे दीकरीना दान एज तन करी साचजो एज तन करी साचवजो। कोई आपे सोना दान कोई आपे रूपा दान कोई आपे दीकरीना दान एज तन करी साचजो।
હૈયાના ભોળા જો અમારે માતા રે દેવા મનડાના મોરા જો એને આપી દીધા દીકરીના દાન એ જ તો